नमस्ते प्रिय प्रेक्षकाः समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी राष्ट्रीयरीत्या षष्टिमार्गे चर्कलं नीलीश्वरं पुनः नीलीश्वरं तळिप्परम्ब मार्गयोः प्रवर्तनकर्माणि अन्तिमघट्टे इति कर्मकारसङ्घः मेगा एञ्जिनियरिङ्ग् एंड इन्फ्रास्ट्रक्चर लिमिटेड संघः प्रास्थौत् वर्षकालात् पूर्वम् अवशिष्टानि प्रधानकर्माणि पूर्तीकरिष्यन्तीति संघ अधिकृताः प्रस्तुवन्तः स्म। चर्कल नीलेश्वरं रथ्यायां 90% कर्माणि पूर्तीकृतानि। सेवनरथ्यायाः सेतूनां च अन्तिमघट्टकर्माणि पूर्तीकरणीयानि। नीलेश्वरं तळिप्परम्ब रथ्यायाः 87% कर्माणि च पूर्तीकृतानि सन्ति। अवशिष्टानि कर्माणि सत्वरं पूर्तीकरिष्यन्ति इति निर्माणसङ्घः प्रास्थौत्। शिष्टास्थापनेभ्यः स्वातन्त्र्यदिनं, गणतन्त्रदिवसं, महात्मागान्धी जयन्ती प्रभृतिषु सार्वजनीनविशेषदिनेषु दीयमानविरामः न करणीयः इति बालाधिकारसङ्घस्य निर्णयः। एतानि दिनानि विज्ञानप्रददिनरूपेण परिवर्तनीयानि इति बालाधिकारसङ्घः प्रस्तौति स्म। बालाधिकारसङ्घस्य अध्यक्षः श्री मनोज कुमार, के शाजु, डॉक्टर विल्सन प्रभृतयः निदेशकाः ईदृशनिर्णये हस्ताक्षरं कृतवन्तः सन्ति। एतत्सम्बन्ध्य निर्णयः सार्वजनीनशिक्षासचिवाय, वनिता शिशु विकसन सचिवाय च निर्देशः अदात्। स्वातन्त्र्यदिने भारतस्य स्वातन्त्र्य समरचरित्राणि, एतदर्थं जीवत्यागं कृतानां त्यागानि च पठनीयानि। गणतन्त्रदिने च राष्ट्रस्य संविधानम् अधिकृत्य पठनं करणीयं च। धन्यवादः।